श्री शिरडी साईबाबा अष्टोत्तरशतनामावली प्रारंभः। ओम श्री साईनाथाय नमः। ओम लक्ष्मीनारायणाय नमः। ओम कृष्णराम शिवमारुत्यादिरूपाय नमः। ओम शेषसायिने नमः। ओम गोदावरी तट शिरडीवासिने नमः। ओम भक्तहृदयाय नमः। ओम सर्वहृद्वासिने नमः। ओम भूतवासाय नमः। ओम भूतभविष्यद्भाववर्जिताय नमः। ओम कालातीताय नमः। ओम कालाय नमः। ओम कालकालाय नमः। ओम कालदर्पदमनाय नमः। ओम मृत्युंजयाय नमः। ओम अमर्त्याय नमः। ओम मूर्त्याभयप्रदाय नमः। ओम जीवधाराय नमः। ओम सर्वाधाराय नमः। ओम भक्तवनसमर्थाय नमः। ओम भक्तावनप्रतिज्ञानसमार्थाय नमः। ओम अन्नवस्त्रदाय नमः। ओम आरोग्यक्षेमदाय नमः। ओम धनमांगल्यप्रदाय नमः। ओम बुद्धिसिद्धिप्रदाय नमः। ओम पुत्रमित्रकलत्रबन्धुदाय नमः। ओम योगक्षेमवहाय नमः। ओम आपद्बान्धवाय नमः। ओम मार्गबन्धवे नमः। ओम भक्तिमुक्तिस्वर्गापदाय नमः। ओम प्रियाय नमः। ओम प्रीतिवर्धनाय नमः। ओम अंतर्यामिने नमः। ओम सच्चिदात्मने नमः। ओम नित्यानंदाय नमः। ओम परमसुखदाय नमः। ओम परमेश्वराय नमः। ओम परब्रह्मणे नमः। ओम परमात्मने नमः। ओम ज्ञानस्वरूपिण्ये नमः। ओम जगत्पित्रे नमः। ओम भक्तानां मातृ नमः। ओम पितृपितामहाय नमः। ओम भक्ताभयप्रदाय नमः। ओम भक्तवत्सलाय नमः। ओम भक्तानुग्रहकान्तकाय नमः। ओम शरणागतवत्सलाय नमः। ओम भक्तिशक्तिप्रदाय नमः। ओम ज्ञानवैराग्यदाय नमः। ओम प्रेमप्रदाय नमः। ओम संसारदौर्बल्यपापकर्म क्षमकारकाय नमः। ओम हृदयग्रन्थिभेदकाय नमः। ओम कर्मध्वंसिने नमः। ओम शुद्धसत्यस्थिताय नमः। ओम गुणातीतगुणात्मने नमः। ओम अनन्तकल्याणगुणाय नमः। ओम अमितपराक्रमाय नमः। ओम जयने नमः। ओम दुर्दर्शाक्षोभ्याय नमः। ओम अपराजिताय नमः। ओम त्रिलोकेशाधिपतये नमः। ओम असत्यरहिताय नमः। ओम सर्वशक्तिमूर्तये नमः। ओम सुलोचनाय नमः। ओम बहुरूपविश्वमूर्तये नमः। ओम अरूपव्यक्ताय नमः। ओम अचिन्त्याय नमः। ओम सूक्ष्माय नमः। ओम सर्वान्तर्यामिने नमः। ओम मनोवागतीताय नमः। ओम प्रेममूर्तये नमः। ओम सुलभदुर्लभाय नमः। ओम असहाय सहायाय नमः। ओम अनाथनाथदीनबान्धवे नमः। ओम सर्वभारभृते नमः। ओम अकर्माणे कर्मसुकर्मिणे नमः। ओम पुण्यश्रवणकीर्तनाय नमः। ओम तीर्थाय नमः। ओम वासुदेवाय नमः। ओम सतांगतये नमः। ओम सत्परायणाय नमः। ओम लोकनाथाय नमः। ओम पापनानघाय नमः। ओम अमृतांसवे नमः। ओम भास्करप्रभाय नमः। ओम ब्रह्मचर्यतपश्चर्यानेनुदिस्मृताय नमः। ओम सत्यधर्मपरायणाय नमः। ओम सिद्धेश्वराय नमः। ओम सिद्धसंकल्पाय नमः। ओम योगीश्वराय नमः। ओम भगवते नमः। ओम भक्तवत्स्याय नमः। ओम सत्पुरुषाय नमः। ओम पुरुषोत्तमाय नमः। ओम सत्यतत्त्वबोधकाय नमः। ओम कामादिसर्वाज्ञानध्वंसिने नमः। ओम अभेदानन्दशुभप्रदाय नमः। ओम समसर्वमतसम्मताय नमः। ओम दक्षिणामूर्तये नमः। ओम श्री वेंकटेशारमणाय नमः। ओम अद्भुतानन्तचर्याय नमः। ओम प्रपन्नार्तिहाराय नमः। ओम संसार सर्वदुःखक्षमाय नमः। ओम सर्ववित्सर्वतोमुखाय नमः। ओम सर्वान्तर्भस्थिताय नमः। ओम सर्वमंगलकराय नमः। ओम सर्वाभीष्टप्रदाय नमः। ओम समरससन्मार्गस्थापनाय नमः। ओम समर्थ सद्गुरु श्री साईनाथाय नमः। इति श्री शिरडी साईबाबा अष्टोत्तरशतनामावली संपूर्णम्।